हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 40 श्लोका 3 इह च सन्ति अनिमिक्तशतानि सन्त्यनिमिक्तशतानि इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततः लघु गम्यताम् ततो लघु गम्यताम् इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः इति च तद्वचसा व्रजनायकः भवत् भवदपायभ्य द्रुतम् आययौ भवदपायभिया द्रुतमाययौ इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघु गम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभिया द्रुतमाययौ
इह च सन्त्यनिमिक्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायकः भवदपायभियादृतमाययौ।